पुष्पाक्षेरणङ्गृत्य कलशस्य मुखे रुद्रकण्ठे विष्णुसमाश्रितः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगुणाश्रितः कुक्षोस्सागराः सर्वे सप्तन्धीपायुर्वेदः सामवेदो हिरण्यगुणः अंघे सोमरोचनारोहणं भाजसेधिवो पार्वतीं स्कन्धलिग्निः शोभास्करीं च शिवें ततः वाणीं भूमि 3 times ओम गंगे च यमुने चैवां गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सकलेटिपे ఇక్కడ ఉన్నటువంటి పూజా సామాగ్రి ఏదైతే ఉంటుందో అన్ని పూజా సామాగ్రి అంతా ఓం పూజాం ద్రవ్యాయ సంప్రోక్ష धैर्यं संप्रोक्ष आत्मानं च संप्रोक्ष ओम मम पवित्रो वां सर्वावस्थान् घतोऽपि वा विस्मरे साम्भमीशानं सदाभ्यां यन्तरशुचिः आं ब्रह्मलोकाकाशेषातालोकलोकपर्वतात् संविजादेव तेभ्यो नित्यं नमो नमः देवं संप्रोक्ष आत्मानं च संप्रोक्ष शित्याध्यासनान्तं विददाः सम्पूज्य तत्र पद्माश्लेषु मध्ये उर्वाणि प्रारक्षन्नेन पीडनशक्तिः पुरयेतु